ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ತುಂಬ ತಿಂಗಳ ನಂತರ ಇಂತಹ ಏಕಾದಶಿ ಬಂದಿದೆ. ಯಾಕಂದ್ರೆ ಈ ಏಕಾದಶಿ ಶನಿವಾರದ ದಿನ ಬಂದಿದೆ ಮತ್ತು ಇವತ್ತು ಎರಡು ಶಕ್ತಿಶಾಲಿ ಯೋಗಗಳಾದ ವೃದ್ಧಿಯೋಗ ಹಾಗೂ ಧ್ರುವಯೋಗಗಳು ಕೂಡ ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಈ ಏಕಾದಶಿಯಂದು ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ದೇವರ ಮೇಲೆ ಭಕ್ತಿಯಿಟ್ಟು ಉಪವಾಸ ಮಾಡಿ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಹಾಗೂ ನಾಳೆ ಬೆಳಿಗ್ಗೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಅನೇಕ ಶುಭ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾಷ್ಟೋತ್ತರ ಶತನಾಮ ಮಂತ್ರ. ಈ ಮಂತ್ರ 90% ಜನರಿಗೆ ಗೊತ್ತಿಲ್ಲ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಹಿಂದಿನ ಜನ್ಮದ ಪಾಪಗಳು ಕ್ಷಣದಲ್ಲಿ ಭಸ್ಮವಾಗಿ ಹೋಗುತ್ತವೆ. ಮಾಡುವ ಎಲ್ಲ ಕೆಲಸದಲ್ಲಿ ಜಯ ಸಿಗುತ್ತದೆ. ಸರ್ವ ಸಂಕಟ ಮತ್ತು ಆಪತ್ತಿನಿಂದ ಈ ಮಂತ್ರ ರಕ್ಷಣೆ ಕೊಡ್ತದೆ. ಮಾನಸಿಕ ಹಾಗೂ ಶಾರೀರಿಕ ಶುದ್ಧಿಯಾಗ್ತದೆ. ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ದೇವರ ಕೃಪೆ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ. ಉತ್ತಮ ಆರೋಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ನವಗ್ರಹ ದೋಷ ನಾಶವಾಗ್ತದೆ ಮತ್ತು ಸಮೃದ್ಧಿ ಹಾಗೂ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಇವತ್ತು ಉಪವಾಸ ಮಾಡಿದವರು ಉಪವಾಸ ಬಿಡುವ ಸಮಯ ನಾಳೆ ಬೆಳಿಗ್ಗೆ ಅಂದರೆ ಜನವರಿ 26ರ ಬೆಳಿಗ್ಗೆ 7:11ರಿಂದ 9:20ರ ಮಧ್ಯದ ಸಮಯ. ಇವತ್ತು ಈ ಮೂರು ಕೆಲಸಗಳನ್ನು ಮಾಡಿ. ಮೊದಲನೇ ಕೆಲಸ, ಇವತ್ತು ಸ್ನಾನ ಮಾಡುವ ನೀರಿಗೆ ಕಪ್ಪು ಎಳ್ಳನ್ನು ಹಾಕಿ ಸ್ನಾನ ಮಾಡಿ. ಎಳ್ಳು ಶುದ್ಧತೆಯ ಪ್ರತೀಕ ಮತ್ತು ಎಳ್ಳಲ್ಲಿ ಶುದ್ಧ ಮಾಡುವ ಗುಣಗಳಿವೆ. ಇವತ್ತು ಸ್ನಾನದ ನೀರಿಗೆ ಕಪ್ಪು ಎಳ್ಳನ್ನು ಹಾಕಿ ಸ್ನಾನ ಮಾಡೋದ್ರಿಂದ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ. ಎರಡನೇ ಕೆಲಸ, ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ದೇವರಿಗೆ ಸೇವಂತಿಗೆ ಹೂವು ಇಟ್ಟು ಪೂಜೆ ಮಾಡಿ ಮತ್ತು ದೇವರಿಗೆ ಎಳ್ಳಿನಿಂದ ತಯಾರಿಸಿದ ಆಹಾರ ಪದಾರ್ಥಗಳನ್ನು ಅಂದರೆ ಸಿಹಿ ಪದಾರ್ಥಗಳನ್ನು ನೈವೇದ್ಯವಾಗಿ ಅರ್ಪಿಸಿ. ಉದಾಹರಣೆಗೆ ಎಳ್ಳುಂಡೆಯನ್ನು ಅರ್ಪಿಸ್ಬೋದು ಅಥವಾ ಕಪ್ಪು ಎಳ್ಳು ಮತ್ತು ಬೆಲ್ಲದ ಪುಡಿಯನ್ನು ಮಿಶ್ರಣ ಮಾಡಿ ನೈವೇದ್ಯವಾಗಿ ಅರ್ಪಿಸ್ಬೋದು. ಉಪವಾಸ ಬಿಟ್ಮೇಲೆ ಈ ನೈವೇದ್ಯವನ್ನು ಸೇವಿಸಿ. ಮೂರನೇ ಕೆಲಸ, ಎಳ್ಳನ್ನು ದಾನ ಮಾಡುವುದು. ದೇವಸ್ಥಾನಕ್ಕೆ ಎಳ್ಳು ದಾನ ಕೊಡ್ಬೋದು ಅಥವಾ ಗೋವಿಗೆ ಎಳ್ಳುಂಡೆಯನ್ನು ತಿನ್ನಿಸ್ಬೋದು ಅಥವಾ ಅವಶ್ಯಕತೆ ಇರುವವರಿಗೆ ಎಳ್ಳನ್ನು ದಾನ ಮಾಡಿ. ಈ ಏಕಾದಶಿಯಲ್ಲಿ ಎಳ್ಳು ತುಂಬ ಮುಖ್ಯವಾದದ್ದು. ಎಳ್ಳನ್ನು ಸಂಸ್ಕೃತದಲ್ಲಿ ತಿಲ ಎಂದು ಕರೆಯುತ್ತಾರೆ. ಹಾಗಾಗಿ ಈ ಏಕಾದಶಿಗೆ ಷಟ್ತಿಲ ಏಕಾದಶಿ ಅನ್ನುವ ಹೆಸರು ಬಂತು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಈ ಮಂತ್ರದಲ್ಲಿ ಲಕ್ಷ್ಮೀತಾಯಿಯನ್ನು ಯಾವ ಹೆಸರಿನಲ್ಲಿ ಕರೆದಿದ್ದಾರೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಸಿ ಅಬ್ದಿಪುತ್ರಿ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸತ್ಯನಾರಾಯಣ್ ನೆಲ್ಹಲ್. ಸತ್ಯನಾರಾಯಣ್ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಷಟ್ತಿಲ ಏಕಾದಶಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು? A Ashadha Ekadashi, B Vaikuntha Ekadashi, C Kartika Ekadashi, D Tilada Ekadashi. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಷಟ್ತಿಲ ಏಕಾದಶಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಶ್ರೀರ್ವಿಷ್ಣುಃ ಕಮಲಾಶಾಂಗೀ ಲಕ್ಷ್ಮೀರ್ವೈಕುಂಠನಾಯಕಃ ಪದ್ಮಾಲಯಾ ಚತುರ್ಬಾಹುಃ ಕ್ಷೀರಾಬ್ಧಿತನಯಾಚ್ಯುತಃ ಜಯಪ್ರದಾ ಜಯಕರಃ ರಕ್ಷತ್ರೀ ಸರ್ವರಕ್ಷಕಃ. ಶ್ರೀರ್ವಿಷ್ಣುಃ ಕಮಲಾಶಾಂಗೀ ಲಕ್ಷ್ಮೀರ್ವೈಕುಂಠನಾಯಕಃ ಪದ್ಮಾಲಯಾ ಚತುರ್ಬಾಹುಃ ಕ್ಷೀರಾಬ್ಧಿತನಯಾಚ್ಯುತಃ ಜಯಪ್ರದಾ ಜಯಕರಃ ರಕ್ಷತ್ರೀ ಸರ್ವರಕ್ಷಕಃ. ಶ್ರೀರ್ವಿಷ್ಣುಃ ಕಮಲಾಶಾಂಗೀ ಲಕ್ಷ್ಮೀರ್ವೈಕುಂಠನಾಯಕಃ ಪದ್ಮಾಲಯಾ ಚತುರ್ಬಾಹುಃ ಕ್ಷೀರಾಬ್ಧಿತನಯಾಚ್ಯುತಃ ಜಯಪ್ರದಾ ಜಯಕರಃ. रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः। पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः। जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः। श्रीर्विष्णुः कमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः जयप्रदा जयकरः रक्षत्री सर्वरक्षकः।